प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते विष्णाद्य ब्रह्मं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयते श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते विष्णाद्य ब्रह्मं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयते श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते विष्णाद्य ब्रह्मं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयते श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते विष्णाद्य ब्रह्मं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य सर्वमेव जय प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते विष्णाद्य ब्रह्मं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयते श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते विष्णाद्य ब्रह्मं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तम उत्तमभवद्भवति सर्वस्याप्ते सर्वस्य सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयते श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान् मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रयत्नं दद्विष्णाय ब्रह्मं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजतु दद्विप्रास विपन्यभोजाग्रवाकं तस्मिन्तते
विष्णाद्य परमं वदगं पर्याप्त्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तम भवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणमतये नतयेतिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां तद्विष्णाय परमं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराय तद्विप्रासो विपन्यवो जाग्रवाकं तस्समिन्दते विष्णाद्य परमं वदकं पर्याप्त्य अनन्तराजाय सर्वस्तोमोदिरात्तम उत्तम भवद्भवति सर्वस्याप्ते सर्वस्य